ओम श्री गुरुभ्यो नमः हरि ओम नेत्रादिम्यहांगे स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकृष्टाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः लोकिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तमोदपिशाचाः ये देवं बालकाः ये तेषां विरोधेन ब्रह्म कर्म समारभे ओं भोः ओं भुवः ओं स्वाः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सदुरेण्यं भर्गो जयसधीमहि धियो यो नः प्रचोदयात् मापूज्यते रसंप्रदं ब्रह्म भोर्भुवस्वरं श्रीभगवदाग्नेय भगवत्री चतुर्विंशवे शोभने द्वितीय मुहूर्ते श्रीमहाविष्णुराज्ञेय वर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतन्मन्त्रे कलियुगे प्रथमभागे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे वेदेरस्य वायुदिग्भागे महानद्योर्मध्यदेशे वर्तमान व्यावहारिक चान्द्रमानेन श्रीप्लवनामसंवत्सरे शुभपक्षे शुभतिथौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणधिष्ठायामस्यान्द्रविदो शतमानस्य गोत्रस्य नाम्यस्य गौतमगोत्रस्य भोगी भुजंगमण्डलामाचरणस्य लक्ष्मीनरसिंहनाम्यस्य गोपालाचार्यस्य सत्यवतीनाम्यस्य यामिनीनाम्यस्य धामिनीनाम्यस्य सहकुटुम्बानां गौतमगोत्रस्य कृष्णमाचार्यनाम्यस्य सूर्यमणिनाम्यस्य ऐश्वर्यनाम्यस्य साई हेमन्तनाम्यस्य सहकुटुम्बानां ब्रह्मऋषिगोत्रस्य अमरतीर्थनाम्यस्य कल्याणीनाम्यस्य अक्षतलक्ष्मीनाम्यस्य रतिकानाम्यस्य सहकुटुम्बानां जनार्दनगोत्रस्य अशोकचार्यनाम्यस्य लक्ष्मीबाईनाम्यस्य सन्तोषकुमारनाम्यस्य नवज्योतिनाम्यस्य कार्तिकेयानाम्यस्य भानुप्रियानाम्यस्य स्वातिनाम्यस्य सहकुटुम्बानां उपनेलगोत्रस्य अशोक यादवनाम्यस्य रूपालीनाम्यस्य कौशिकनाम्यस्य सूरलनाम्यस्य सहकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनाम्यस्य वैशालीनाम्यस्य वैशालीनाम्यस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डिनाम्यस्य श्रीदेवीनाम्यस्य साई मनस्विनाम्यस्य साई मनोजनाम्यस्य सहकुटुम्बानां तिरुसालगोत्रस्य नारायणनाम्यस्य अन्नपूर्णानाम्यस्य शशाङ्केन कृष्णसायनं सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनाम्यस्य उमानाम्यस्य साई प्रीतमरेड्डिनाम्यस्य सहकुटुम्बानां इरिकिनोलगोत्रस्य शरच्चन्द्रारेड्डिनाम्यस्य सुप्रियान्स्य भगवान् रेड्डिनाम्यस्य शोभानाम्यस्य सहकुटुम्बानां कुर्दनोलगोत्रस्य हर्षवर्धनरेड्डिनाम्यस्य मनीषानाम्यस्य नरसिंहारेड्डिनाम्यस्य इन्दुमतीनां सहकुटुम्बानां साङ्ख्यान्सगोत्रस्य श्रीशैलनाम्यस्य विजयलक्ष्मीनाम्यस्य श्रीकानाम्यस्य अनुषानाम्यस्य वर्णिकानाम्यस्य श्रीनाथनाम्यस्य स्रवन्तीनां सहस्रां सहकुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहस्य सोनीनाम्यस्य विकासनाम्यस्य अभिषेकनां सहकुटुम्बानां श्रीकुणोलगोत्रस्य महिपालरेड्डिनाम्यस्य मञ्जुलानाम्यस्य यशवन्तरेड्डिनाम्यस्य कवितानां सहकुटुम्बानां सवरसेनगोत्रस्य मनोहरचार्यनाम्यस्य श्रीयोधनाम्यस्य कृष्णानाम्यस्य बालाजी वेङ्कटनाम्यस्य सहकुटुम्बानां धामर्यगोत्रस्य वेङ्कटरमणानाम्यस्य लक्ष्मीनां सहकुटुम्बानां भवनस्य गोत्रस्य वंशीकृष्णानाम्यस्य हिमदानां सहकुटुम्बानां वैद्यमहर्षिगोत्रस्य विजयकुमारनाम्यस्य कल्याणनाम्यस्य विष्णुवर्धिकानाम्यस्य योन् सूर्यानाम्यस्य सहकुटुम्बानां विभ्रशेट्टगोत्रस्य विकासनाम्यस्य पावनेनाम्यस्य लक्ष्मीश्रीनाम्यस्य वैभवानां सहकुटुम्बानां विगुलपालगोत्रस्य मल्लेशनाम्यस्य नागमणिनाम्यस्य परमेश्वरनाम्यस्य साहित्यनाम्यस्य माधवनां सहकुटुम्बानां विपल्लगोत्रस्य नागवेङ्कटसन्दीपनाम्यस्य मोनिकानाम्यस्य ज्ञानजतीन्द्राम्नाम्यस्य वेङ्कटरावनाम्यस्य श्यामलानां सहकुटुम्बानां पैडिपालगोत्रस्य बाबू रावनाम्यस्य शिवकुमारानाम्यस्य कृष्णकिरणाम्यस्य विनायक आदिनाम्यस्य दीप्तिमाधवनाम्यस्य कियानाम्यस्य रोहितानां सहकुटुम्बानां पशुपनेलगोत्रस्य सत्यनारायणस्य चन्द्रकरणाम्यस्य नवीनकुमारस्य निधनं सहस्रं दक्षिणानां सहकुटुम्बं जालकुलगोत्रस्य मोहन रेड्डिनाम्यस्य वाणीनाम्यस्य ऋषिकेश रेड्डिनाम्यस्य सहकुटुम्बानां चिरकुनोलगोत्रस्य वेणुगोपालरेड्डिनाम्यस्य उमादेवीनाम्यस्य हर्षवर्धनरेड्डिनाम्यस्य हरिवर्धनरेड्डिनाम्यस्य सहकुटुम्बानां बसवनेलगोत्रस्य शिवप्रसादनाम्यस्य स्वातेनाम्यस्य सरितेन सुब्बानां वेङ्कटरमणानां सहकुटुम्बानां
भारद्वाजगोत्रस्य फणिरान्नाम्यस्य शेषुनाम्यस्य वेङ्कटश्रीकान्तनाम्यस्य सह कुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौण्डान्यस्य अनितानाम्यस्य शशिधरगौण्डान्यस्य सतीशगुणसुचरितानाम्यस्य आदित्यगौण्ड कृतिकानाम्यस्य विनयकुमारगौण्डान्यस्य अवन्तिकानां सह कुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौण्डान्यस्य राधिकानां सौम्यानाम्यस्य विजयसायिगौण्डान्यस्य श्राव्यानां सह कुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौण्डान्यस्य स्वरूपिणीनाम्यस्य साहित्यगौण्डं सङ्गीतानां सह कुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनाम्यस्य रुणानाम्यस्य फल्गुनीनां सह कुटुम्बानां रामानुजगोत्रस्य सन्दीपनाम्यस्य श्रावणीनाम्यस्य श्रेयान्तानां सह कुटुम्बानां भास्करब्रह्मरसगोत्रस्य नागराजुनाम्यस्य श्रीलतानाम्यस्य शिवकुमारनाम्यस्य आकाङ्क्षानाम्यस्य सह कुटुम्बानां मिथुनकुलगोत्रस्य ईश्वररावणाम्यस्य सत्यवतीनाम्यस्य लोकेशान्ति नन्दितानाम्यस्य गुरुचरणनाम्यस्य मिहिरानां किशोरनां श्रीलतानाम्यस्य निखिलनांस्य निकितानांस्य गान्धीनांस्य नेतुकमण्डलश्रणां सह कुटुम्बानां मातृगोत्रस्य सूर्यनारायणमूर्तिनाम्यस्य करुणश्रणां सह कुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजुनाम्यस्य सीतानाम्यस्य प्रत्यक्षां सायरक्षितानां सह कुटुम्बानां दक्षिणमहाबलिगोत्रस्य शङ्करनाम्यस्य लक्ष्मीदेवीनाम्यस्य मनोहरनाम्यस्य भानुतेजनाम्यस्य मिहिरानाम्यस्य गौतमनां सह कुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतरावणस्य सुवर्णसंहितानां जरितानां सह कुटुम्बानां भारतीयगोत्रस्य साम्बशिवदीपकनाम्यस्य शैलजानां श्रुतीनां प्रभादेवीनां सह कुटुम्बानां वसिष्ठमहर्षिगोत्रस्य साई दिनेशनाम्यस्य श्रावणीनाम्यस्य रिहान्नाम्यस्य सह कुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन रावणाम्यस्य रेणुकानाम्यस्य साई प्रेक्षणान्यस्य पीजनान्यस्य सह कुटुम्बानां छंदगुडगोत्र संतोषकुमारनाथ रहितानांस्य वेङ्कटम्मानाम्यस्य सह कुटुम्बानां गौतमस्गोत्रस्य पट्टाभि रामाशरणनाम्यस्य माधवीनां सह कुटुम्बानां भार्गवस्गोत्रस्य रविचन्द्रनाम्यस्य रामानीरानाम्यस्य सह कुटुम्बानां आत्रेयसगोत्रस्य एयं वंशीनाम्यस्य लक्ष्मीदिव्यानाम्यस्य लक्ष्मीप्रख्यानाम्यस्य सह कुटुम्बानां निर्वरोडगोत्रस्य रवीन्द्रनाथरेड्डि सुभाष निहारकरेड्डि कार्तिकरेड्डि रामकुमारेड्डि नागलक्ष्मणं सह कुटुम्बानां कासपरिगोत्रस्य अनुरान्यस्य अभिजानं सह कुटुम्बानां कासपरिगोत्रस्य प्रवीणकुमारनाम्यस्य अमानसत्रिनां च मानसनं सह कुटुम्बानां मुत्तमेडिगोत्रस्य सरोजिनीभायनाम्यस्य भाग्यानाम्यस्य श्रीनिवासाम्यस्य कवितानाम्यस्य सिद्धार्थनं सहस्राणां सह कुटुम्बानां सोमराजगोत्रस्य इन्द्रभायनं च मोहन दिवकं श्रुतीनां च अभिषेकनं सह कुटुम्बानां कुलगोत्रस्य राजेन्द्रनाम्यस्य निर्मलानाम्यस्य नितेष्टान्यस्य प्रणेष्टान्यस्य सह कुटुम्बानां कुरदालगोत्रस्य अभिषेकनाम्यस्य रेणुकानाम्यस्य अजित्रीणां च रेयांशान्यस्य सह कुटुम्बानां भारद्वाजगोत्रस्य दत्तुषानाम्यस्य अमानाम्यस्य विनायकनां सह कुटुम्बानां वसवनेडिगोत्रस्य अशोककुमारनाम्यस्य शारदानाम्यस्य हरीष्टाम्यस्य विक्टोरियानाम्यस्य दियानाम्यस्य सह कुटुम्बानां पाण्डवगोत्रस्य बालकृष्णनाम्यस्य मञ्जुलानाम्यस्य नीरदानाम्यस्य तेजशीलं च मेयशीलं देवान्तं सह कुटुम्बानां
सुगर्भगोत्रस्य दयानंद यादव नाम्नस्य वरलक्ष्मी नाम्नस्य वाणिज्य नंदन नाम्नस्य नागराजु यादव नाम्नस्य सह कुटुंबानां उडमालगोत्रस्य रोशन नाम्नस्य इंदु नाम्नस्य अक्षता नाम्नस्य निष्ठा नाम्नस्य सह कुटुंबानां कन्नगोलगोत्रस्य साई किरण नाम्नस्य प्रतिभा नाम्नस्य षण्मुखानन्दं सह कुटुंबानां भारतगोत्रस्य ततन बालराजन नंद्या राणीनंदस्य ऐश्वर्या चिदानंद कार्तिकेय राजनंद सह कुटुंबानां जमदीप निगोत्रस्य शंकर रावणाम्नस्य शोभा राणीनंदस्य शिवकुमार नाम्नस्य राधिका नाम्नस्य गायत्री नाम्नस्य महेश नाम्नस्य श्रिया नाम्नस्य सह कुटुंबानां कौंडिन्यगोत्रस्य जयराम गौड नाम्नस्य राणी नाम्नस्य अरुणकुमार नाम्नस्य निकिता नाम्नस्य हर्षवर्धन नाम्नस्य सह कुटुंबानां चंद्रबालगोत्रस्य हरिप्रसाद रेड्डी ज्योतिन जितेंद्र प्रसाद रेड्डी मनीष प्रसाद रेड्डी सह कुटुंबानां परशुराम गोत्रस्य जयकुमार नाम्नस्य लता देवी नाम्नस्य आर्द्रा नाम्नस्य आर्यनं सह कुटुंबानां कौंडिन्यगोत्रस्य वासुगौड नाम्नस्य काव्य नाम्नस्य प्रणवी नाम्नस्य यशस्विनं सह कुटुंबानां मारट्टगोत्रस्य हनुमन्तराणं लक्ष्मीनंस्य भारतनं स्वाति नाम्नस्य रुक्मिणी साहित्यनं सह कुटुंबानां मधुरपालगोत्र सुधाकर रेड्डी सरोजनाम्नस्य वंशी कृष्णानंदस्य हरिदिव्यान स्वरा बेबीनंस्य मयूर खानं सह कुटुंबानां टंगुटूर गोत्रस्य वरुण कुमार रेड्डी सुष्मन तन्विहांस्य मदन मोहन रेड्डी भूलक्ष्मी देवनं सह कुटुंबानां कौंडिन्यगोत्रस्य धनचक्रं नाम्नस्य राजेश्वर हर्षवर्धन गौडं सह कुटुंबानां सिद्ध सनातन गोत्रस्य मधुरपालगोत्र सुधाकर रेड्डी सरोजनाम्नस्य वंशी कृष्णानंद हरिदिव्यान स्वरा बेबीनंस्य मयूर खानं सह कुटुंबानां टंगुटूर गोत्रस्य वरुण कुमार रेड्डी लक्ष्मण तन्विहां मदन मोहन भूलक्ष्मी देवनं सह कुटुंबानां कौंडिन्यगोत्रस्य धनचक्रं गौडनाम्नस्य राजेश्वर नाम्नस्य हर्षवर्धन गौडं सह कुटुंबानां सनातन गोत्र सिद्धार्थन प्रियदर्शन शोभाराणं सह कुटुंबानां सनातन गोत्रस्य सिद्धार्थनाम्नस्य प्रियदर्शन शोभाराणस्य सह कुटुंबानां मुदनगोत्रस्य रामगोपाल रेड्डी रावणस्य गोवर्धन रेड्डी विजयलक्ष्मण सह कुटुंबानां मार्कंडेय गोत्रस्य वेणुगोपाल नाम्नस्य वाणेश्वरी नाम्नस्य विनीत नाम्नस्य प्रत्युषनं सह कुटुंबानां कोमनोल गोत्रस्य अच्युता रेड्डी नाम्नस्य पद्मा नाम्नस्य राजेश रेड्डी नाम्नस्य अमृतानंद सह कुटुंबानां विधबालगोत्रस्य रविशंकर नाम्नस्य रजनी नाम्नस्य महेश विजयलक्ष्मण सह कुटुंबानां वशिष्ठगोत्रस्य विश्वनाथ रवींद्र नाम्नस्य निर्मला नाम्नस्य अभिजित्रान्स्य सह कुटुंबानां भारतगोत्रस्य मधुनारायणस्य निखिलानंद सह कुटुंबानां काश्मीरगोत्रस्य रमादेवी नाम्नस्य मनोजानंस्य सूर्य रावणं सह कुटुंबानां कौंडिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लम राजू शर्मा नाम्नस्य मीनाक्षी देवी नाम्नस्य सह कुटुंबानां टंगुटूरगोत्रस्य संतोष रेड्डी प्रशासन हंसिनी रेड्डी नाम्नस्य प्रशांत रेड्डी सह कुटुंबानां कौंडिन्यगोत्रस्य वसंतगौड नाम्नस्य साईचंद्र दीपांशगौड दक्षिणं देवद्रनं सह कुटुंबानां शिवगोत्रस्य संतल कुमार नाम्नस्य स्टेल्ला नाम्नस्य विजय कुमार सूर्यकुमार नाम्नस्य कार्तिकेय नाम सह कुटुंबानां नागेंद्र महर्षिगोत्रस्य रंजित कुमार नाम्नस्य मनीषा नाम्नस्य रेणुका नाम्नस्य धीर नाम्नस्य ध्रुव नाम्नस्य सह कुटुंबानां गौतम कुमार नाम्नस्य सह कुटुंबानां गौतमगोत्रस्य फणिकुमार नाम्नस्य सौजन्य नाम्नस्य वेंकट नागरिकेशं सह कुटुंबानां सूर्यकुलगोत्रस्य राजेंद्र नाम्नस्य सुरेखा नाम्नस्य शिवराम कृष्णप्रसाद नाम्नस्य बालाजी प्रसाद नाम्नस्य कलावचनं सह कुटुंबानां धनुंदेवगोत्रस्य वीरवेंकट सत्यनारायण वर्मनाम्नस्य वाणिनाम्नस्य सृजन वर्मन लक्ष्मी श्रुति नाम्नस्य सह कुटुंबानां वशिष्ठगोत्रस्य वेंकट सौम्यजन शिल्पनाम्नस्य धिया नाम्नस्य अर्जुनं सह कुटुंबानां मुडावलगोत्रस्य महेश नाम्नस्य शारदा नाम्नस्य सुमन नाम्नस्य मीनाक्षी सह कुटुंबनिर्मन्दलगोत्रस्य वेंकट कृष्णमूर्ति नाम्नस्य वीरवाणी नाम्नस्य दाक्षिणानंद हेमबिन्दुनं सह कुटुंबानां देवचलगोत्रस्य जगन्मोहन राव नाम्नस्य भावना सायमानसनं भारतनं सह कुटुंबानां राजनागोत्रस्य श्री कल्याणं सुधारण श्री वैष्णवनं सह कुटुंबानां श्री वैष्णव नाम्नस्य सह कुटुंबानां रेणुलगोत्रस्य अश्विन रेड्डी नाम्नस्य पावनी नाम्नस्य
टीना रेड्डी रेयान रेड्डी कुटुंबानं पेदलपत्र राकेश कुटुंबानं कोणालिपत्र दुर्गा प्रसाद चुप्प लक्ष्मी यशवंत वेंकट साई कुमार शालिका गौरी प्रिया कुटुंबानं सुवर्ण सपुत्र अग्निमित्रण श्रुति अरोष्टम ज्ञानेश्वर रत्नमाला सह कुटुंबानं परिगोत्र अरुण कुमार बबिधन गुणवर्धन सह कुटुंबानं परिगोत्र अनिल कुमार सत्यस्वप्न सतीश वंशिकांत चंद्रकरण चंद्रकरण कुटुंबानं चेकुलगोत्र मोहन रेड्डी सचितान श्री लवनितान श्री लक्ष्मण राधा रेड्डी सह कुटुंबानं कौंडलगोत्र रंगैगौंड मंगम्मन साईराम तुलसीनं सह कुटुंबानं चिन्नचेट्लगोत्र वेंकट गुरुशरण कार्तिक बद्रीमन महालक्ष्मी साई श्रीनिवास रावण सत्यवती सह कुटुंबानं काप्रवेणगोत्र राधेयानंद अंजम्मानंद कृष्णानंद अंगामणिनं श्रीकांत मुरळीनं ज्योत्सनं सह कुटुंबानं पतिकामगोत्र राधाकृष्णं ममदन दीपकानंद वैशालीनंद वेंकटरावनंद लीलानंद मनकुलगोत्र राधा मुट्टन सुशीलन दिनेश कुमार पावनीनंद साईरानंद सह कुटुंबानं भुजनकुलगोत्र रंजित कुमार प्रियंकानंद अभ्यानंद आर्यानंद सह कुटुंबानं धन्यगोत्र रामसामेश्वर रावनंद सुजातानंद सह कुटुंबानं बुद्धनागुल ब्रह्मर्षिगोत्र शिवकुमार रमेश भवानीनं विवेकमन श्रुतीनं सह कुटुंबानं पुरमनोलगोत्र कोटेश्वर रावणं देशकुमारिणं वेंकट साईनंद अजितानंद सह कुटुंबानं शिवगोत्र साई किरणंद हेमलतन पद्मानंद शैलजानंद सह कुटुंबानं शिवगोत्र साई किरणंद हेमलतानंद पद्मानंद शैलजानंद सह कुटुंबानं बसनेडगोत्र श्रीकांतानंद ममतानंद मुकुंद श्रेयानंद मुकुंदनंद अनुराधानंद सह कुटुंबानं कौंडिन्यगोत्र श्रीनिवास राजनंद कृष्णकुमार ऋषिकेश श्रीलक्ष्मण सह कुटुंबानं रेदलगोत्र चंद्रशेखर रेड्डी मधुरी माधुरीनंद साई कृष्ण रेड्डी वंशकृष्ण वंशी कृष्ण रेड्डी वज्रम्मन सह कुटुंबानं बालदेवगोत्र पुल्लयनंद हेमलतन सिद्धार्थ साईचंद्रनंद भार्गवन साहसन सूर्य तेजानंद सह कुटुंबानं कौंडिन्यगोत्र श्रीधर गौंड रजितानंद हर्षवर्धन परिणयनं सह कुटुंबानं लेशेट्लगोत्र प्रभाकर रेड्डी वामसीनंद नाग ईश्वरीनं सह कुटुंबानं कौंडिन्यगोत्र प्रदीप पद्मावती वसंती बाला महेश्वर सह कुटुंबानं चिरकुलगोत्र नरेश नागराणी मनीश्वर सात्विक मन्नट मनमन सह कुटुंबानं पालगोत्र सौमय्यनं रूपादेवी शरण्यनं नितीश दिनेशनं सह कुटुंबानं गोत्र पतंगी नरसिंहानंद पतंगी नरसिंहानंद सुमित्रान लक्ष्मीपतिनं गीतानंद वेदानंद आराध्यानं सह कुटुंबानं पुलिगोल्लगोत्र दोट्ल वेंकटेश्वरनंद वेंकटरत्नंद रमेश सह कुटुंबानं सनातनगोत्र श्रीनिवासनंद पूर्णिमानंद राहुलनंद रम्यश्रीनं सह कुटुंबानं बैडिबारगोत्र मरेंदर रेड्डी लिंगारेड्डी वसुमतीनं विजय भास्कर रेड्डी हरिप्रियन तन्वी रेड्डी मंदिर रेड्डी सह कुटुंबानं देवगोत्र कुमार बाबुनंद प्रशांतीनंद यजुर्वेद कुमार वेंकट आनंदमन सह सतीश सूर्यगोत्र राघभूषणंद ललितानंद वीरेंद्रनं सुमन सिंह अशित आद्यानंद अय्यन सह कुटुंबानं बड़दल्लिगोत्र वेंकटेश्वरनंद लक्ष्मीनंद वेंकट साई चैतन्यानंद सह कुटुंबानं
ओम श्रीमात्रे नमः। श्री भगवताग्नेय भगवत्री इत्यर्थं प्रातःसंध्यां देवी वजुनदा पूजा करिष्येवं ध्यानम् मंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके देवी नारायण नमस्ते श्रीमात्रे नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थम् अक्षतानि समर्पयामि पादयोः समर्पयामि। ओम भद्रं कर्णेन स्कन्धान देवाः भद्रं पश्येमार्चुतयेत्राः श्रीरङ्गे स्तिष्ठवागं तस्तनोपि विषेम देवैदं विदायुः तस्न इन्द्रो पुत्रस्तवाः तस्न पूजा विश्ववेदाः तस्ति नस्तार्क्षरिष्टनेमिः तस्ति नो बृहस्पतिर्ददातु। ओम सहना भवतु सहनौ पुनक्तु सह वीर्यं करवामहे ते अस्मिनावधीतमस्तु मा विद्विषामहे। ओम शान्तिः शान्तिः शान्तिः। ओम हिरण्यवर्णां मरणीं सौनरदस्रजां इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमुमावहं तामावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं कामस्सम्भुजानं तस्मपूर्वाण्डदमद्याम् अश्विनादप्रबोधिनीं यं देवीमुपह्मये श्रीर्मा देवी दिशतां कामोद्दामिरण्यप्राकारामार्द्रानुनन्द्यं दत्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह वह्मये श्रियं चन्द्रां प्रभातां यदा ज्वलन्तीं प्रियं लोके देवतिष्ठामुदारां तां पद्मिनीमेन्द्रणमां प्रपद्ये लक्ष्मीर्मेण सदां तां मृणीम् आदित्यवर्णे तपदोजि जातो वनस्पतिस्थो वृक्षोदबिल्वः तस्य फलानि तपसां सन्तु मायान्तरायाश्च भाष्य लक्ष्मीः उपैतुमां देवतगः कीर्तिश्च परिणातः प्रादुर्भूतोऽस्मिनास्तेऽस्मिन् कीर्तिमृत्युं ददातु मे क्षुत्तिवाजामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभोजमतमृत्युं च सर्वान् निर्मल मे गृहात् अन्धद्वारां दुरादृशां नित्यपुष्टां करेशने ईश्वरेकं सर्वभूतानां तामिह वह्मये श्रियं श्रीर्मे भजतु लक्ष्मीर्मे नक्षतु अनधक्का ममाकोदं पादसत्यमसीमहे वसोनागं तपमन्नस्य महे श्रीश्रियतामितः अर्धमेन प्रजा भूतामनीदम्बवकर्दमां श्रियं भाष्य मे कुले मातरं पद्ममारिणे आपश्रीनिर्सिद्धानिक्लेदवशमे गृहं देवीं मातरं प्रियं वास्य मे कुले आर्द्रां पुष्करणीं पुष्करवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदमुमावह आर्द्रां यकरणीं विष्णुं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमुमावह तां महावह जातवेदो लक्ष्मीमर्मगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽस्वान् पुरुषानहम् एतद्य प्रयतो भूत्वा दशजादाज्यवन्वहं धियः पञ्चदशस्कन्दस्मैकामश्चेतञ्जपेत् आनन्दः कर्तमश्चैव दिग्लीदैः श्रुता अशयस्तेऽर्त्यः पुत्रा स्वयं दिदेति देवता पद्मानने पद्मपूरो पद्माक्षि पद्मसम्भवे त्वन्माहं हदस्य पद्माक्षि येन सौख्यं लभाम्यहम् अस्मदायि च गोदायि वरदायि महाधने धनं मे दिशतां देवी वरकामार्थसिद्धये पुत्रपौत्रधनं धान्यम् अष्टस्राजायोर्दं सूर्याग्ने सर्ववन्दे महालक्ष्मी वाक्स्महे धनमञ्जन धनं सूर्यो धनपतिः धनमिन्द्र हस्पतिर्वर्णं धनमस्पते वैनदे सोमं पिब दुरुद्रः सोमन्दनः सोमिनो मह्यन्ददाति सोमिने क्रोधो नदमाश्चर्यं नरो भुवनाशिवामतिः भवन्तर्दवन्दानां तानां द्वेषोक्तं जपेत्तदा वर्गन्तसेऽपि भावैव प्रस्यविद्युतः सोऽहं कृते सर्वबीजान्यवक्त्रम् अद्भुतोदहि पद्मप्रिये पद्मे पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले उत्पादपत्रम् ऐदन्निदत्वान् याता पद्मासनस्था
विपुलकटिजटी वज्रपत्र यदाक्षी गम्भीरावर्तनाभिस्तरभरणमित रुद्रवस्त्रोत्तरीयां लक्ष्मीर्दुर्गे हरेन्द्रैर्मणिगणगजस्नामिदहेमकुम्भैः नित्यं च वर्णहस्तामोषतु गृहे यमानस्य गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजनीयां हेरङ्गदामेश्वरीं ध्याते पूर्णमस्योनिदां लोकैकदूताङ्गरां श्रीमन्मन्दकटाक्षलक्करिभवद्ब्रह्मेन्द्रनुदाधरां रां त्रैलोक्यप्रदर्शितां वन्द्ये मुकुन्दप्रियां लक्ष्मीश्च वसन्नामधर्वदा वराङ्गसोपादमभीतिमुद्रां वैर्वान्ते बालनस्तां बालाकोटिप्रतिभाननेत्रां लक्ष्मीर्मोक्षलक्ष्मी जय लक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना वसुर्वदावराङ्गसो विपुली पालकपरिषद् सर्वाधिके शरण्यत्र्यंबके देवी नारायणचन्द्रमातु महादेवी विद्महे विष्णुपत्नी तन्नो लक्ष्मी सूर्यादं निर्मातिरेण नानाविधपरमलपत्रस्य पूजां विभुमाचन्द्रमप्रियामि ओम श्रीमात्रे नमः श्रीमातं पुष्पानमर्पयामि श्रीमात्रे नमः ओम श्रीमात्रे नमः यज्ञो वेदार्थं मक्षदानमर्पयामि श्रीमात्रं गन्धं गन्धद्वारा भ्रातृजा नित्यवदुष्टां करेष्णे मेश्वरीगं सर्वभूतानां तामेव येनेते वरायिणी दूर्वारोहन्तु पुष्पिणे कुण्डलिकान् समुद्रस्य ग्रहेम्यं श्रीमात्रे नमः अलङ्करणार्थं मक्षदानमर्पयामि श्रीमात्रे नमः नानाविधपरिमलपत्रपुष्पभूजान् कुङ्कुमार्चनं हरे कुङ्कुमार्चनं करिष्ये ओम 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 प्रकृते नमः विकृते नमः विद्याय नमः श्रद्धाय नमः विभूत्यै नमः श्रद्धे नमः परमात्मिकाय नमः वाचे नमः पद्मालयाय नमः पद्माय नमः सुखये नमः स्वाहाय नमः स्वधाय नमः स्वधाय नमः अन्याय नमः किरणमयाय नमः लक्ष्मे नमः नित्यपुष्टाय नमः सुधावत्ये नमः आदित्ये नमः विद्ये नमः दीप्त्याय नमः वसुधाय नमः सुधारिण्ये नमः कमलाय नमः शान्ताय नमः कामाख्ये नमः क्रोधसम्भवाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः नागाय नमः अशोकाय नमः हरिवल्लभाय नमः अमृताय नमः दीप्त्याय नमः पुष्टये नमः दैरतनाशिन्ये नमः ऋतुपुष्करण्ये नमः पुष्टये नमः दारिद्र्यनाशिन्ये नमः ऋतुपुष्करण्ये नमः शान्ताय नमः कृष्णमाल्यामराय नमः प्रिये नमः भास्कर्ये नमः दिल्वनिलयाय नमः हरारोहाय नमः सत्संजय नमः सुन्दराय नमः रागाय नमः हरिण्ये नमः हेममारण्ये नमः अनदान्यगत्ये नमः उदये नमः सौम्याय नमः भवेत्मकदानन्दाय नमः लक्ष्मी नमः प्रदाय नमः हरिण्ये नमः हेममारण्ये नमः अनदान्यगत्ये नमः उदये नमः सौम्याय नमः भवेत्मकदानन्दाय नमः लक्ष्मी नमः प्रदाय नमः हिरण्यप्राकाराय नमः धन्याय नमः याय नमः गणादेव्याय नमः कृष्णमख्यस्वसुदाय नमः नारायणमस्तुदाय नमः दारिद्र्यनाशिन्ये नमः सर्वभद्रवारिण्ये नमः दुर्गाय नमः महाकाल्याय नमः ब्रह्मा विष्णुदेवात्मने नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः
ओम श्रीमात्रे नमः नानाविधपरमणपत्रपुष्पभूजान् कुङ्कुमार्चनं समर्पयामि धूपम् ओम सर्वदेवानां आग्नेय सर्वदेवानां धूपमृतदेवं धूपमाग्रावयामि ख्यात देवन्दर्शयामि नैवेद्यं महोर्भस्वः दशद्ररेण्यं नैवेद्यं महोर्भस्वः दशद्ररेण्यं ताम्बूलात्मकं श्रीमात्रेव कर्पूरनीराजनम् ओम सम्राजं च विराजं च विश्वहर्याजनो गृहे लक्ष्मीराष्ट्रसंकेत्य मातगुम्मदामसि नित्यमंगलानि भवन्तु प्रियप्रदामे गुणवायां नत्ताय देवदेव धाताय नशवानां च अमृते सत्यप्रतिष्ठितं श्रीमात्रं नीराजनं दर्शयामि चिकित्सति ఇక్కడ చూపించండి చేసేసాను ఆరాంచి నీరాజనం దర్శయామి నీరాజనంతరం శుద్ధ ఆచమనీయం సమర్పయామి నీరు చూపించండి ఫోన్ చేసుకోండి చూపించండి అంతే ఇక్కడ వచ్చేసి అంతే ओम श्रीमात्रे नमः मंत्रोत्सवं राजाधिराजाय प्रधाय दाहिने नमो वयं वै श्रवणाय महेश्वरंगा मानकामकामाय मच्छिंगामेश्वरो वै श्रवणदातु कुबेराय वै श्रवणाय महाराजाय नमः आत्मा भूतेशुभाय विष्णुशत्वं यज्ञ संहत्कार समन्त सगुण बुद्ध सगुण विष्णु सगुण मात्रं प्रजापतिर्तावा वज्रतिरसमं ब्रह्म गौरवासुरं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवी विद्महे विष्णुमर्ति धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो सर्गेन्द्रशास्त्रज्ञानं सर्वोदारं ब्रह्मायते ब्रह्मज्योमे सदा शिवं वेदोक्तवर्णदिव्या मंत्रपुष्पमर्पये श्रीमात्रे नमः प्रदक्षिण नमस्कार शास्त्र नमस्कार पूजन क्रियां श्रीमात्र मंत्र क्रियाहीन भक्तिहीन पर यत्पूजन यायवर भवनं देवान षोडशोपचार पूजन कुङ्कुमार्चनं समर्पयामि